तर्पणमार्जनम् भवमहादावाग्निनिर्वापणम् श्रेयः कैरवचन्द्रिका वितरणम् विद्यावधूजीवनम् आनन्दाम्बुधिवर्धनम् प्रतिपदम् पूर्णामृतास्वादनम् सर्वात्मस्नपनम् परम् विजयते श्रीकृष्णसङ्कीर्तनम् नाम्नामकारि बहुधा निज सर्वशक्तिः तत्रार्पिता नियमितः स्मरणेन कालः एतादृशी तव कृपा भगवन् ममापि दुर्दैवमीदृशमिह जनिनानुरागः तृणादपि सुनीचेन तरोरपि सहिष्णुना अमानिना मानदेन कीर्तनीयः सदा हरिः न धनम् न जनम् न सुन्दरीम् कविताम् वा जगदीश कामये मम जन्मनि जन्मनीश्वरे भवताद्भक्तिरहैतुकी त्वयि अयि नन्दतनुज किङ्करम् पतितम् माम् विषमे भवाम्बुधौ कृपया तव पादपङ्कजस्थितधूलीसदृशम् विचिन्तय नयनम् गलदश्रुधारया वदनम् गद्गदरुद्धया गिरा पुलकैर्निचितम् वपुः कदा तव नाम ग्रहणे भविष्यति युगायितम् निमेषेण चक्षुषा प्रावृषायितम् शून्यायितम् जगत्सर्वम् गोविन्द विरहेण मे आश्लिष्य वा पादरताम् विनष्टु माम् अदर्शनान्मर्म हताम् करोतु वा यथा तथा वा विदधातु लम्पटो मत्प्राणनाथस्तु स एव न परः हरे कृष्ण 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 हरे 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 राम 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 हरे हरे